श्रीमते रामानुजाय नमः। श्री गुणरत्नकोशः श्री पराशर भट्टार्यः श्री गंगेश पुरोहितः श्री वत्सांकसुत श्रीमान् श्रेयसे मे स्तुभूयसे। श्रियै समस्त चित्तचिद्विधानव्यसनं हरेः अंगीकारिभिरालोकैः सार्थयन्त्यै कृतोऽञ्जलिः। श्रियै समस्त चित्तचिद्विधानव्यसनं हरेः अंगीकारिभिरालोकैः सार्थयन्त्यै कृतोऽञ्जलिः। उल्लासपल्लवितपालितसप्तलोकी निर्वाहकोरकितनेमिकटाक्षलीलां श्रीरङ्गहर्म्यतलमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भत् प्रतिदिशभुजशाखश्रीसखानोकहर्धिः स्तननयनगुरुच्छस्पारपुष्पद्विरेफा रचयतु मयि लक्ष्मीकल्पवल्लीकटाक्षान्। यद्भ्रूभङ्गाः प्रमाणं स्थिरचररचनातारतं ये मुरारेः वेदान्तास्तत्त्वचिन्तां मुरभिदुरसि यत्पादचिह्नैस्तरन्ति। भोगोपोद्घातकेलीचुलकितभगवद्वैश्वरूप्यानुभावा सानश्रीरास्त्रिणीतामृतलहरिधीलङ्घनीयैरपाङ्गैः। यद्यावत्तव वैभवं तदुचितस्तोत्राय दूरे स्पृहा स्तोतुं केवयमित्यतश्च जगृहुः प्राञ्चो विरिञ्चादयः। अप्येवं तव देवि वां मनसयोर्भाषानभिज्ञं पदं का वाचः प्रयतामहे कवयितुं स्वस्ति प्रशस्त्यै गिरां। स्तोतारं तमुशन्ति देवि कवयो यो विसृणीते गुणान् स्तोतव्यस्य ततश्च ते स्तुतिधुरामयेव विश्राम्यति। यस्मादस्मदमर्षणीयफणिति स्वीकारतस्ते गुणाः क्षान्त्यौदार्यदयादयो भगवति स्वां प्रश्नुवीरं प्रथां। सूक्तिं समग्रयतु न स्वयमेव लक्ष्मीः श्रीरङ्गराजमहिषीमधुरैः कटाक्षैः। वैदग्ध्यवर्णगुणगुम्भनगौरवैर्यां कण्डूलकर्णकुहराः कवयो धयन्ति। अनाघ्रातावद्यं बहुगुणपरिणाहि मनसो दुहानं सौहार्दं परिचितमिवासापि गहनं पदानां सौभ्रात्रादनिमिषनिषेव्यं श्रवणयोः। त्वमेव श्रीर्मह्यं बहुमुखयवाणी विलसितम् श्रियश्री श्रीरङ्गेशय तव च हृद्यां भगवतीं श्रियं त्वत्तोऽप्युच्चैर्वयमिह प्रणामः श्रुतरां। दृशौते भूयास्तां सुखतरलतारे श्रवणतः पुनर्हर्षोत्कर्षात् स्फुरतु भुजयो कञ्चुकशतम्। देवि श्रुतिं भगवतीं प्रथमे पुमांसः त्वत्सद्गुणौघमणिकोशगृहं गृह्णन्ति। तद्वारपाटलपटूनि च सेतिहास सन्तर्कणस्मृतिपुराणपुरःसराणि। आहुर्वेदानमानं कतिचन कतिचाराजकं विश्वमेतत् राजन्वत् केचिदीशं गुणिनमपि गुणैस्तं दरिद्राणमन्ये। भिक्षावन्येषु राजं भवमिति च जडास्ते तलातल्यकार्षुः। एते श्रीरङ्गहर्म्याङ्गणकनकलते न क्षणं लक्ष्यमासन् मनसि विलसताक्ष्णा भक्तिसिद्धाञ्जनेन श्रुतिशिरसि निगूढं लक्ष्मीते वीक्षमाणाः। निधिमिव महिमानं भुञ्जते येऽपि धन्याः ननु भगवति दैवीं सम्पदं देवि जाताः। अस्येषाना जगत इति ते धीमहे यां समृद्धिं श्री श्री सूक्तं बहुमुखयते तां च शाखानुशाखम्। इष्टे कश्चिज्जगत इति यः पौरुषे सूक्त उक्तः त
तम चत्वत्तम परमधि जगा उत्तरष्टानुवाकः उद्बाहुस्त्वाम् परिषद सावाहनैकाम् नियन्त्रीम् श्रीमद्रामायणमपि परम् प्राणिति त्वच्चरित्रे स्मर्तारुस्मज्जननीयतमे सेतिहासैः पुराणैः निन्युर्वेदानपि च ततमे त्वन्महिम्नि प्रमाणम् आदुग्रामनियामकादपि विभोरा सर्वनिर्वाहकात् ऐश्वर्यं यदि होत्तरोत्तरगुणं श्रीरङ्गभर्तुः प्रिये तुङ्गं मङ्गलमुज्ज्वलं गरिमवत्पुण्यं पुनः पावनं धन्यं यत्तदश्च वीक्षणभुवस्ते पञ्चशा विप्रुषः एको मुकातपत्रप्रचलमणिगणात्कारिमौलिर्मनुष्यः दृप्यद्दन्तावलस्थो न गणयति न तान् यत्क्षणं क्षोणिपालान् यत्तस्मै तिष्ठतेऽन्यः कृपणमशरणो दर्शयन् दन्तपङ्क्ति तत्ते श्रीरङ्गराजप्रणयिनयनो दञ्चितं न्यञ्चिताभ्याम् रतिर्मति सरस्वती धृतिसमृद्धिसिद्धिश्रिया सुधा सखि यतो मुखं चलिषेत्तव ब्रूलता ततो मुखमथेन्दिरे बहुमुखीमहं पूर्विकाम् विगाह्य च वशं वदा परिवहन्ति कुलङ्कषाः सहस्थिरपरित्रसव्रजविदिञ्चना किञ्चनैः अनोका बृहस्पतिप्रबलविक्लवप्रक्रियम् इदं सदसदात्मना निखिलमेव निम्नोन्नतम् कटाक्षतदुपेक्षयोस्तव हि लक्ष्मीतत्ताण्डवम् काले शंसति योग्यतां चितचितोरन्योन्यमालिङ्गतोः भूताहं कृतिबुद्धिपञ्चकरणी स्वान्तप्रवृत्तीन्द्रियैः अण्डानावरणैः सहस्रमकरोत्तान् भूर्भुवः सर्वतः श्रीरङ्गेश्वरदेवि ते